जय श्री राधे। प्रिय दर्शकों, आप सभी का हमारे YouTube channel सरल कर्मकांड एवं भजन सीखे हरिओम पर स्वागत है। आज हम आपको संपूर्ण पूजन मंत्र बताने जा रहे हैं। वैदिक एवं लौकिक दोनों प्रकार के मंत्रों को बताएंगे। सर्वप्रथम पूजन सामग्री एकत्रित कर लेते हैं, तब आचमन प्राणायाम आदि करते हुए स्वस्ति वाचन का पाठ करके और संकल्प कर लेते हैं। इसके उपरांत हम जिस देवी देवता का पूजन करने जा रहे हैं उनका ध्यान करते हैं, हाथ में अक्षत पुष्प लेके। तो आइए आज हम आपको संपूर्ण पूजन मंत्र बताएंगे, गणपति और गौरी गणेश के सहित। यही मंत्र प्रत्येक पूजन में उपयोग आने वाले हैं। दुग्ध स्नान, दही स्नान, प्राण प्रतिष्ठा मंत्र यही सब उपयोग में आते हैं। चाहे आप शंकर जी का पूजन करें, विष्णु जी का पूजन करें, केवल ध्यान मंत्र आदि बदलते हैं, प्रार्थना मंत्र आदि बदलते हैं, तो आप अलग से सीख लीजिए। परंतु यह संपूर्ण मंत्र प्रत्येक पूजन में उपयोग आने वाले हैं। तो आइए हम सभी लोग भगवान गणेश जी के ध्यान सहित पूजन मंत्र को सीखते हैं। अक्षत पुष्प लेकर सर्वप्रथम गणेश जी का ध्यान। हिंदी में बंदा हूँ शंभु भवानी के नंदने आनन कंदनी कंदपति जय, दीनन दायक रिद्धि व सिद्धि के हे गण नायक मुप पसी जय, बुद्धि के दाता गजानन आनन मोरी को बुद्धि सुबुद्धि करी जय, मूसक वाहन छाण विनायक पूजा में आई के आसान की जय, जय गण नायक सिद्धि विनायक मंगल दायक मोक्ष प्रदाता, हो तुम ही सभी शुभदायक कष्ट हरु हे भाग्य विधाता, रिद्धि ओ सिद्धि के स्वामी तुम ही हो पिता शुभ लाभ के हे भवदाता, छोड़ी के गोदी मगोरी के आओ तुम्हें आज भक्त तुम्हारा बुलाता, तुम्हें आज भक्त तुम्हारा बुलाता। गजाननं भूतगणादिसेवितं कपीत्थजम्बू फलचारुभक्षणम् उमासुतं शोकविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजं, नमामि विघ्नेश्वरपादपङ्कजम्। भगवती गौरी जी का ध्यान। नमो देव्यै महादेव्यै शिवायै सततं नमः, नमः प्रकृत्यै भद्रायै नियताः प्रणताः स्मताम्। भगवती गौरी जी का ध्यान हिंदी में। शक्ति स्वरूपा सुमंगल कारिणी काजे सवरती हो साविकी माँ, होती कृपा जो तुम्हारी रहे तो बने सब काजे न देर लगे माँ, सीता ने पूजा तुम्हारी किया तो प्रसन्न हुए वर रामे मिले माँ, मेरी भी कामना पूर्ण करो मातु गौरी हमारा भी कष्ट हरो माँ, मातु गौरी हमारा भी कष्ट हरो माँ। भगवान गणेश जी भगवती गौरी जी के पास अक्षत पुष्प चढ़ाते समय बोले, ध्यानार्थे अक्षतम पुष्पम समर्पयामि। तत्पश्चात अक्षत पुष्प लेकर भगवान गणेश जी का आवाहन करें इस मंत्र के द्वारा। हरि ओम गणानां त्वा गणपति गुं हवामहे प्रियाणां त्वा प्रियपति गुं हवामहे निधीनां त्वा निधिपति गुं हवामहे वसु मम आहमजानि गर्भदम त्वं जासि गर्भधम्मा। एहे हिरम्ब महेशपुत्रं समस्तविघ्नौघविनाशदक्ष माङ्गल्यपूजा प्रथमं प्रधान ग्रहाण पूजां भगवन्नमस्ते। ॐ भूर्भुवः स्वः सिद्धिबुद्धिसहिताय गणपतये नमः। गणपतिं आवाहयामि, स्थापयामि, पूजयामि च। हाथ की अक्षत गणेश जी पर चढ़ा दें। फिर अक्षत लेकर गणेश जी के दाहिनी ओर गौरी जी का आवाहन करें इस मंत्र के द्वारा। ॐ अम्बे अम्बिके अम्बालिके न मानयति कश्चन सशस्वकः सुभद्रकां पीलवासिनीं मा हेमाद्रितनयां देवी वरदां शङ्करप्रियां लम्बोदरस्य जननी गौरीं मावाहयाम्यहम्। ॐ भूर्भुवः स्वः गौर्याय नमः। गौरीं मावाहयामि, स्थापयामि, पूजयामि च। हाथ के अक्षत गौरी जी पर चढ़ा दें। यदि आप गणेश गौरी का प्रतिष्ठा करना चाहते हैं तो फिर अक्षत पुष्प लेकर प्रतिष्ठा करें इस मंत्र के द्वारा। ॐ मनो ज्योतिर्जुखदामाजस्य बृहस्पतिर्जग्मिमं तनोतरिष्टुं जग्जग्गं समिमं दधातु विश्वे देवास इह मादयन्तामो प्रतिष्ठो। अस्यै प्राणा प्रतिष्ठन्तु, अस्यै प्राणाः चरन्तु च, अस्यै देवत्वमाचर्य मामहेतुश्च कश्चन। गणेशाम्बिकेषु प्रतिष्ठते वरदे भवेताम्। प्रतिष्ठापूर्वकम् आसनार्थे अक्षतान् समर्पयामि। गणेशाम्बिकाभ्यां नमः। गणेश गौरी के पास अक्षत पुष्प समर्पित कर दें। तत्पश्चात पाद्य अर्घ आचमनीय स्नानीय पुनराचमनीय के लिए इस मंत्र के द्वारा आप चढ़ा सकते हैं। ॐ देवस्य त्वां सवितुः प्रसवेष्णुर्बाहुभ्यां पूष्णो हस्ताभ्याम्। एतानि पाद्य अर्घ आचमनीय स्नानीय पुनराचमनीयानि समर्पयामि। गणेशाम्बिकाभ्यां नमः। इतना कहकर जल चढ़ा दें। इसके बाद दूध से स्नान करवाएं इस मंत्र के द्वारा। ॐ पायः पृथिव्यां पाय औषधेखु पायो दिव्यन्तरिक्षे पायोधः पयसतिः प्रदिशः सन्तु मह्यं कामधेनुसमद्भूतं सर्वेषां जीवनं परं पावनं यज्ञहेतुश्च पयस्नार्थमर्पितम्। ॐ भूर्भुवः स्वः गणेशाम्बिकाभ्यां नमः। पयस्नानं समर्पयामि। पयस्नानान्ते शुद्धोदक स्नानं समर्पयामि। दूध से स्नान करवाने के बाद शुद्ध जल से स्नान कराएं और एक चम्मच जल चढ़ा दें गणेश गौरी जी के पास। इसके बाद दही से स्नान करवाएं इस मंत्र के द्वारा। ॐ दधिक्रावाणो आकारिखं जिष्णुरसस्य वाजिनः सुरभीनो मुखाकरत्प्रण आयुग्ं खितारिखत पयसस्तु समद्भूतं मधुराल्यं शशिप्रभं दध्यानि तं मया देव स्नानार्थं प्रतिगृह्यताम्। ॐ भूर्भुवः स्वः गणेशाम्बिकाभ्यां नमः। दधिस्नानं समर्पयामि। दधिस्नान्ते शुद्धोदकस्नानं समर्पयामि। एक चम्मच जल चढ़ा दें। तत्पश्चात इसके बाद घृत स्नान करवाएं घी द्वारा। ॐ घृतं मे मच्छे घृतमस्य योनिर्घृते श्रितो घृतमश्वधाम अनुस्वधाम वहमदयस्व स्वाहा कृतं प्रखभक्षिहव्यं मा नवनीतसमुत्पन्नं सर्वसन्तोषकारकं घृतं तुभ्यं प्रदास्यामि स्नानार्थं प्रतिगृह्यताम्। ॐ भूर्भुवः स्वः गणेशाम्बिकाभ्यां नमः। घृतस्नानं समर्पयामि। घृतस्नानान्ते शुद्धोदकस्नानं समर्पयामि। एक चम्मच जल फिर से चढ़ा दें। इसके बाद मधुरस से स्नान करवाएं मधु। ॐ माधुब्बातारितायते माधुच्छरन्ति सिन्धवः मादद्वीर्णः सन्तबुखधे मधुनक्तमुतोखसो मधुमत्तपार्थिगं राजः मधुदेवरस्तु नः पिता। पुष्परेणुसमद्भूतं सुस्वादु मधुरं मधु तेजः पुष्टिकरं दिव्यं स्नानार्थं प्रतिगृहीयताम्। ॐ भूर्भुवस्वः गणेशाम्बिकाभ्यां नमः। मधुस्नानं समर्पयामि। मधुस्नान्ते शुद्धोदक स्नानं समर्पयामि। एक चम्मच जल चढ़ा दें। इसके बाद शर्करा स्नान मंत्र, शक्कर से स्नान करवाएं। ॐ अपागं रसमुदवयसगं सूर्ये सन्तागं समाहितम् अपागं रसस्य जो रसस्तभू गृह्णामुत्तमामुपायामगृहीतु सीन्द्राय त्वा जुष्टं गृह्णां मेखते जोनिन्द्राय त्वां जुष्टतमं मा इच्छुरसमद्भूतां शर्करां पुष्टिदां शुभां मलापहारिकां दिव्यां स्नानार्थं प्रतिगृहीयताम्। ॐ भूर्भुवस्वः गणेशाम्बिकाभ्यां नमः। शर्करा स्नानं समर्पयामि। शर्करा स्नानान्ते शुद्धोदक स्नानं समर्पयामि। शुद्धोदक स्नानान्ते शुद्धा आचमनीय जलं समर्पयामि। इसके बाद पंचामृत से स्नान करवाएं इस मंत्र के द्वारा। ॐ पञ्चनद्यः सरस्वतीमपियन्ति शस्त्रोत्साह सरस्वती तु पञ्चधासु देशे भवत्सरित पञ्चामृतं मया नीतं पयोदधि घृतं मधु शर्कराया समायुक्तं स्नानार्थं प्रतिगृहीयताम्। ॐ भूर्भुवस्वः गणेशाम्बिकाभ्यां नमः। पञ्चामृतं समर्पयामि। पंचामृत स्नानान्ते शुद्धोदक स्नानं समर्पयामि। एक चम्मच जल चढ़ा दें। शुद्धोदक स्नानान्ते शुद्धा आचमनीय जलं समर्पयामि। इसके बाद जल मिश्रित चंदन गणेश गौरी पर लगा दें इस मंत्र के द्वारा। ॐ आगुं सुनाति आगुं सुः पृच्छतां परुखा परुः गन्धस्ते सोमो ममवतु मदाय रसो अच्युतः मलयाचल सम्भूत चन्दनेन विनिस्मृतम् इदं गन्धोदक स्नानं कुङ्कुमक्तां च गृहीयताम्। ॐ भूर्भुवस्वः गणेशाम्बिकाभ्यां नमः। गन्धोदक स्नानं समर्पयामि। गन्धोदक स्नानान्ते शुद्धोदक स्नानं समर्पयामि। शुद्ध जल से स्नान करा दें एवं एक चम्मच जल चढ़ा दें। शुद्धोदक स्नानान्ते शुद्धा आचमनीय जलं समर्पयामि। इसके बाद शुद्ध जल से स्नान करवाएं इस मंत्र के द्वारा। शुद्धोदक स्नानम। ॐ शुद्धवालः सर्वशुद्धवालो मणिवालस्त आश्विनः सीतः सीताक्षोरुणस्ते रुद्राय पशुपतये कर्णा यामा औलित्वा रौद्रा नभोरूपाः पार्जन्याः गंगा च यमुना चैव गोदावरी सरस्वती नर्मदा सिंधु कावेरी स्नानार्थं प्रतिगृहीयताम्। ॐ भूर्भुवस्वः गणेशाम्बिकाभ्यां नमः। शुद्धोदक स्नानं समर्पयामि। आचमन शुद्धोदक स्नानान्ते आचमनीयं जलं समर्पयामि। इसके बाद वस्त्र चढ़ाएं गणेश गौरी जी के पास या पहना सकते हैं। ॐ यो वा सुवासः परवीते आगासौ श्रेयान् भवति जायमानः तं धीरासः कयौ उन्यन्ति साध्यो मनसः देवयन्ताः। शीतवातोष्णशास्त्राणां लज्जाया रक्षणं परं देहलङ्कारणं वस्त्रमतः शान्ते प्रयच्छ मे। ॐ भूर्भुवस्वः गणेशाम्बिकाभ्यां नमः। वस्त्रं समर्पयामि। आचमन वस्त्रान्ते आचमनीयं जलं समर्पयामि। इसके बाद उपवस्त्र अर्थात रक्त सूत्र चढ़ाएं। ॐ सुजातो ज्योतिखा सह शर्म वरूथमा सदस्वः। वासु अग्ने विश्वरूपगशं व्यववस्व विभावसु यस्य भावेन शास्त्रोक्तं कर्म किंचन सिद्ध्यति। उपवस्त्रं प्रयच्छामि सर्वकर्मोपकारकम्। ॐ भूर्भुवः स्वः गणेशाम्बिकाभ्यां नमः। उपवस्त्रम् उपवस्त्रभावे रक्तसूत्रं समर्पयामि। उपवस्त्रान्ते आचमनीयं जलं समर्पयामि। इसके बाद गणेश जी को यज्ञोपवीत पहनाएं। यज्ञोपवीतं परमं पवित्रं प्रजापतेर्या सहजं पुरस्तात् आयुष्यमग्रं प्रतिमुञ्च शुभ्रं यज्ञोपवीतं बलमस्तु तेजः। यज्ञोपवीतिमसि यज्ञस्य तां यज्ञोपवीतेनोपहनयामि। नौभिस्तन्तुभिर्युक्तं त्रिगुणं देवतामयम् उपवीतं मया दत्त ग्रहण परमेश्वर। ॐ भूर्भुवः स्वः गणेशाम्बिकाभ्यां नमः। यज्ञोपवीतं समर्पयामि। यज्ञोपवीतान्ते आचमनीयं जलं समर्पयामि। इसके बाद चंदन लगाएं इन मंत्रों के द्वारा। ॐ त्वां गन्धर्वा अखनस्त्वामिन्द्रस्त्वां बृहस्पतिः त्वमोषधे सोमो राजा विद्वान् यस्मादमुच्यत। श्रीखण्डं चन्दनं दिव्यं गन्धाढ्यं सुमनोहरं विलेपनं सुरश्रेष्ठ चन्दनं प्रतिगृह्यताम्। ॐ भूर्भुवः स्वः गणेशाम्बिकाभ्यां नमः। चन्दनानुलेपनं समर्पयामि। इसके बाद अक्षत चढ़ाएं भगवान गणेश गौरी जी के पास। ॐ अच्छन्नमीम दन्तः वा प्रिया अधोखत अस्तोखस्वभानवो विप्रानविष्टयामतिजो जान्विते हरि। अच्छतास्तुरश्रेष्ठ कुङ्कुमक्ताः सुशोभिताः मया निवेदिता भक्ता ग्रहाण परमेश्वर। ॐ भूर्भुवः स्वः गणेशाम्बिकाभ्यां नमः। अक्षतान् समर्पयामि। इसके बाद पुष्पमाला पुष्प चढ़ाएं इस मंत्र के द्वारा। ॐ औषधिः प्रतिमो दद्धोऽं पुसुवतिः प्रसुवरिः अश्वायुसजित्वरीर्विरुधा पारिष्णवः माल्यादीन सुगन्धीनि मालत्यादीनि वै प्रभु मया हितानि पुष्पाणि पूजार्थं प्रतिगृह्यताम्। ॐ भूर्भुवः स्वः गणेशाम्बिकाभ्यां नमः। पुष्पमालां समर्पयामि। इसके बाद दूर्वा चढ़ाएं इस मंत्र के द्वारा। ॐ काण्डात् काण्डात् परोहन्ते परुखा परुखास्परि एवानो दूर्वे प्रतनुसहस्रेण शतेन च दूर्वाकुरान् सुहरितान् व्रतान् मङ्गलप्रदान् अनीतस्त्वपूजार्थ ग्रहाण गणनायक। ॐ भूर्भुवः स्वः गणेशाम्बिकाभ्यां नमः। दूर्वाकुरान् समर्पयामि। इसके बाद सिंदूर चढ़ाएं। ॐ सिन्धूरिव परागणेषु घनासु वातप्रमेयाः प्रतियन्ति जहवा घृतस्य धारा अरुखो न वाजे काष्ठाभिन्नूर्भिपिन्वमानः। सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनं शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम्। ॐ भूर्भुवः स्वः गणेशाम्बिकाभ्यां नमः। सिन्दूरं समर्पयामि। इसके बाद अबीर गुलाल आदि नाना परिमल द्रव्य इस मंत्र के द्वारा चढ़ाएं। ॐ अहिरीव भोगैः पर्येति बाहुं परिबाधमानः हस्तग्नो विश्वा वयुनानि विद्वान् पुमान् पुमागं सम्परिपातु विश्वतः। अबीरं च गुलालं च हरिद्रादिसमन्वितं नानापरिमलद्रव्यं ग्रहाण परमेश्वर। ॐ भूर्भुवः स्वः गणेशाम्बिकाभ्यां नमः। नानापरिमलद्रव्याणि समर्पयामि। इसके बाद सुगंधित द्रव्य चढ़ाई इस मंत्र के द्वारा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्युर्मुक्षीयमामृतात्। दिव्यगन्धसमायुक्तं महापरिमलाद्भूतं गन्धद्रव्यमिदं भक्त्या दन्तं वै प्रतिगृह्यताम्। ॐ भूर्भुवः स्वः गणेशाम्बिकाभ्यां नमः। सुगन्धिद्रव्यं समर्पयामि। इसके बाद अगरबत्ती या धूप जलाकर। धूप दिखाएं इस मंत्र के द्वारा ओम धूरसि धूर्वधूर्वन्तं धूर्वतं युष्मान् धूर्वतितं धूर्वयं वयं धूर्वामः देवानामसि वहिनतमग्ं शशितमं प्रपितमं जुष्टतमं देवहुतं मा वनस्पतिरसोद्भूतो गन्धाढ्यो गन्धोत्मः आघ्रेया सर्वदेवानां धूपोऽयं प्रतिगृहीयताम्। ओम भूर्भुवः स्वः गणेशाम्बिकाभ्यां नमः धूपमाघ्रेयामि। इसके बाद दीप, प्रत्यक्ष दीप दिखाएं इस मंत्र के द्वारा ओम अग्निर्ज्योतिर्ज्योतिरग्निर्स्वाहा सूर्यो ज्योतिः सूर्यः स्वाहा अग्निर्वर्चो ज्योतिर्वर्चः स्वाहा सूर्यो वर्चो ज्योतिर्वर्चः स्वाहा ज्योतिः सूर्यः सूर्यो ज्योतिः स्वाहा साज्यञ्च संयुक्तं वह्निना मया दीपं गृहाण देवेश त्रैलोक्यं तिमिरापहं भक्त्या दीपं प्रयच्छामि देवाय परमात्मने त्राहि मां निर्याद् घोरा दीपज्योतिर्नमोऽस्तु ते। ॐ भूर्भुवः स्वः गणेशाम्बिकाभ्यां नमः दीपं दर्शयामि प्रत्यक्षं दीपं दर्शयामि। इसके बाद हस्त प्रक्षाल्य ऋषिकेशवाय नमः कहकर हाथ धो लें। नैवेद्य को प्रोक्षित कर गंध पुष्प से आच्छादित करें। तदंतर जल से चतुष्कोण घेरा लगाकर भगवान के आगे रखें। इस मंत्र के द्वारा भोग लगाएं। ॐ नाभ्या आसीदन्तरिक्षगं शीर्ष्णोर्देवो समवर्तत पदभ्यां भूमिर्दिशा श्रोता तथा लोकाङ्गकल्पयन्या त्वदीयं वस्तु गोविन्दं तुभ्यमेव समर्पयेत् ग्रहाणाय समुखो भूत्वा प्रसीद परमेश्वर। शर्करा खाद्य खाद्यानि दधिक्षीरघृतानि च आहारं भक्ष्य भोजन च नैवेद्यं प्रतिगृहीयताम्। ॐ भूर्भुवः स्वः गणेशाम्बिकाभ्यां नमः नैवेद्यं निवेदयामि। नैवेद्यान्ते आचमनीयं जलं समर्पयामि। इसके बाद ऋतुफल चढ़ाएं इस मंत्र के द्वारा ॐ याः फलनिर्याः अफला पुष्पा यस् पुष्पणिः बृहस्पति प्रसृष्टानो मुञ्चगं हसः इदं फलं मया देव स्थापितं पुरस्तौ तेन मे सफलावाप्तिर्भवेत् जन्मनि जन्मनि। ॐ भूर्भुवः स्वः गणेशाम्बिकाभ्यां नमः ऋतफलान् समर्पयामि। फलान्ते आचमनीयं जलं समर्पयामि। ऋतुफल चढ़ाने के बाद बाएं और दाएं हाथ में हल्दी सिंदूर लगाकर गणेश गौरी जी पर करोतवर्तन करें इस मंत्र के द्वारा। आगं सुनाति आगं सुः पृच्छतां परुखा परुः गन्धस्ते सोमो ममवतु मदाय रसो अच्युतः चन्दनं मलयोद्भूतं कस्तूर्यादिसमन्वितं करोर्तवर्तनाङ्कं देव ग्रहाण परमेश्वर। ॐ भूर्भुवः स्वः गणेशाम्बिकाभ्यां नमः करोर्तवर्तनाङ्कं चन्दनं समर्पयामि। करोदवर्तन के बाद तांबूल यानी पान सुपारी इलायची लौंग लगाकर समर्पित करें इस मंत्र के द्वारा। ॐ यत्पुरुषेण विखा देवा यज्ञमतन्वत वसन्तोऽस्यासीदाज्यं ग्रीष्मिधमासरद्धभिः पूङ्गे फलं महादिव्यं नागवल्ली दलहरितं एलादिचूर्णसंयुक्तं ताम्बूलं प्रतिगृहीयताम्। ॐ भूर्भुवः स्वः गणेशाम्बिकाभ्यां नमः मुखवासार्थं एला लवांग पूंगी फलं सहितं तांबूलं समर्पयामि। तांबूल चढ़ाने के बाद दक्षिणा चढ़ाएं इस मंत्र के द्वारा। हिरण्यगर्भः समवर्तताग्रे भूतस्य जातः प्रतिरेक आसीत् सदाधार पृथिवी दामुते मां कस्मै देवा अभिखाभिधेयं मा हिरण्यगर्भगर्भस्थं हेमबीज विभावसु अनन्तपूर्णफलदमतः शान्ते प्रयच्छ मे। ॐ भूर्भुवः स्वः गणेशाम्बिकाभ्यां नमः कृतयः पूजयाः साधुण्यार्थे द्रव्यदक्षिणां समर्पयामि। द्रव्यदक्षिणा समर्पित कर दें। यहाँ पर दक्षिणा आदि के बाद कर्पूर आरती करते हैं, नहीं तो प्रार्थना कर लें और इसके उपरांत खड़े होकर दिव्य आरती करें इस मंत्र के द्वारा। यदग्गं हवे प्रजननं मे अस्तु दशवीरग्गं सर्वगणग्गं स्वस्तये। आत्मशनि प्रजा शनि पशु शनि लोक संज्ञा अग्निः प्रजां बाहुलां मे करोतन्नं पयोरेतु असुमासु धत्व। ॐ आराति पार्थगं रजः पितुर्पैधमाभिः दिवा सदा गंसि बृहति वितिष्ठ आत्वैखे वर्तते तमः। कदली गर्भसम्भूतं कर्पूरं तु प्रदीपितम् आरातिकमहं पूर्वे पश्चिमे वरदो भव। ॐ भूर्भुवस्वः गणेशाम्बिकाभ्यां नमः। आरार्तिक्यं समर्पयामि। आरती के बाद जल गिरा दें। आरती के बाद पुष्पांजलि अर्पित करें इस मंत्र के द्वारा। ॐ यजनेन यजमयजन्त देवस्तानि धर्माणि प्रथमान्यासन्न देहनाकं महिमानः सचन्त्र यत्र पूर्वे साध्याः सन्तु देवाः। ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। हरिः ॐ कात्यायने च विद्महे कन्याकुमारी च धीमहि तन्नो दुर्गे प्रचोदयात्। नाना सुगंध पुष्पाणि यथा कालोद्भवानि च पुष्पांजलिर्मया दत्त ग्रहाण परमेश्वर। सुमन सुगंधित सुमन लय सुमन सुगंधि सुजान पुष्पांजलि अर्पण करूं देव करो शिवकार। ओम भूर्भुवस्सुः गणेशाम्बिकाभ्यां नमः। मंत्र पुष्पांजलि समर्पयामि। पुष्पांजलि के बाद प्रदक्षिणा करें इस मंत्र के द्वारा। ॐ ये तीर्थानि प्रचरन्ति शिखाहस्तानि खङ्गिणः ते खागुं सहस्रयोजनेन धनवानि तन्मसि। यानि कानि च पापानि जन्मान्तर्गतानि च तानि सर्वाणि नश्यन्ति प्रदक्षिणा पदे पदे। इस मंत्र के द्वारा प्रदक्षिणा करें। तत्पश्चात विशेषार्घ ताम्र पात्र में जल चंदन अक्षत फूल फल दूर्वा आदि दक्षिणा रखकर अर्घ पात्र को हाथ में लेकर निम्नलिखित मंत्र पढ़ें। रक्ष रक्ष गणाध्यक्ष रक्ष त्रैलोक रक्षक भक्तानां भयं कर्ता त्राता भव भवानुवाद देव मातुर्कृपा सिंधु खड़मातुर्गज प्रभु वर दत्तं वरं देहि वांछितं वांछितार्थद अनेन सफलार्घे वरदोष सदा मम। ॐ भूर्भुवः स्वः गणेशाम्बिकाभ्यां नमः। विशेषार्घं समर्पयामि। गौरी गणेश का प्रार्थना करें इस मंत्र के द्वारा। ॐ विघ्नेश्वराय वरदाय सुरप्रियाय लम्बोदराय सकलाय जगद्धिताय नागाननाय श्रुतियाज्ञविभूषिताय गौरीसुताय गणनाथ नमो नमस्ते। भक्तार्तिनाशन पराय गणेश्वराय सर्वेश्वराय शुभदाय सुरेश्वराय विद्याधराय विकटाय च वामनाय भक्त प्रसन्न वरदाय नमो नमस्ते। नमस्ते ब्रह्मरूपाय विष्णुरूपाय ते नमः। नमस्ते रुद्ररूपाय करुरूपाय ते नमः। विश्वरूप स्वरूपाय नमस्ते ब्रह्मचारिणे भक्तप्रियाय देवाय नमस्तुभ्यं विनायक। त्वां विघ्नशत्रुदलनेति च सुन्दरेति भक्तप्रियेति सुखदेति फलप्रदेति विद्याप्रदेति गहरेति च ये स्तुवन्तु तेभ्यो गणेश वरदो भव नित्यमेव। त्वं वैष्णवी शक्तिरनन्त वीर्या विश्वस्य बीजं परमासि माया सम्मोहितं देवि समस्तमेतत् त्वं वै प्रसन्ना भुवि मुक्तिहेतुः। ॐ भूर्भुवः स्वः गणेशाम्बिकाभ्यां नमः। प्रार्थना पूर्वकं नमस्कारान् समर्पयामि। साष्टांग नमस्कार करें। गणेश पूजनेन कर्म यन्न्यूनमादिकं कृतं तेन सर्वेण सर्वात्मा प्रसन्नोस्तु सदा मम। अनयः पूजया गणेशाम्बिके प्रियतां नमः। ऐसा कहकर समस्त पूजन कर्म भगवान को समर्पित कर दें। आसन के नीचे एक चम्मच जल डालकर उसे अपने हाथों से माथे पर लगाए और बोले, इंद्राय नमः, शक्राय नमः। तो ये थी संपूर्ण मंत्रों सहित गणेश गौरी जी का पूजन विधि। आपको पूजा विधि कैसी लगी कमेंट करके ज़रूर बताएं। साथ ही मेरे चैनल को सब्सक्राइब करना ना भूलें। बोलिए विघ्न विनाशक गणेश भगवान की जय। बोले गौरी माता की जय। राधे राधे।